श्री गुरुभ्यो नमः। श्री महागणाधिपते नमः। श्री महालक्ष्मी सरस्वती नमः। श्रीमात्रे नमः। हरि ओम। ओम देवी वाचोजनयन्त देवास्तां विस्वरूपाः पशु वदन्ते स्थानो मन्द्रेशमध्यन्धाराभ्ये दुर्वाकस्मानोपसस्तयतो यस्यो नाम रूपाभ्यां या देवी सर्वमङ्गलाः त्रयोसां स्मृणात्सां सर्वतो जयमङ्गलम्। ओम पवित्रोः पवित्रावा सर्वावस्थितो पिता यत्परेषु पुण्डरीकाक्षाय सर्वेभ्यः भ्यन्ताय शुचिः पुण्डरीकाक्षाय नमः। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं नवग्रहं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशमनेकदन्तं भक्तानां एकदन्तमुपास्महे तदेव लग्नं चन्द्रदेवा ताराबलं चन्द्रदेवा लक्ष्मीपते देवीं स्मरामि यत्र योगी श्रीकृष्णो यत्र पार्वतो त्रिपुरः तत्र श्रीजोभद्रत्रिवाणी त्रिमत्रिमः स्मृते सकलकल्याणभाजनं यत्र जयते पुरुषस्तमजं नित्यं सर्वदा कार्येषु सर्वदा नास्ति देशमङ्गलम् येषां प्रतिष्ठितो भगवान् मङ्गलाय नमः। लाभस्तेषां जयस्तेषां गतस्तेषां परमः येषां इति वस्यामो हृदयस्थो जनार्दनः आपदामहत्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते। ओम श्री लक्ष्मी नारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। सजीववन्दनाभ्यां नमः। कर्मदेवशिष्टाभ्यां नमः। श्री सीतारामाभ्यां नमः। श्री गौरीशङ्करदेवताभ्यां नमः। श्री ग्रामदेवताभ्यां नमः। कुलदेवताभ्यां नमः। सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमः। ओम गणानां गणपतिं भवामहे कविं कवीनामुपस्थवस्तवं ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनश्रवन्नवतिविश्वेदसागमयमुहूर्तमुहूर्तमस्तु। वक्रतुण्डमहाकायकोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवा सर्वदा कार्येषु सर्वदा। श्री महागणाधिपतये नमः। ओम चन्नागेशवाय स्वाहा। ओम नारायणाय स्वाहा। ओम माधवाय स्वाहा। ओम गोविन्दाय नमः। ओम विष्णवे नमः। ओम मधुसूदनाय नमः। ओम त्रिविक्रमाय नमः। ओम वामनाय नमः। ओम श्रीधराय नमः। ओम ऋषिकेशाय नमः। ओम पद्मनाभाय नमः। ओम दामोदराय नमः। ओम संकर्षणाय नमः। ओम वासुदेवाय नमः। ओम प्रद्युम्नाय नमः। ओम अनिरुद्धाय नमः। ओम पुरुषोत्तमाय नमः। ओम अदोक्षजाय नमः। ओम नारसिंहाय नमः। ओम अच्युताय नमः। ओम जनार्दनाय नमः। ओम भूपेन्द्राय नमः। ओम हरये नमः। ओम श्रीकृष्णाय नमः। ओम श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तु भगवत्साचां एते गुरुवारकाः एतेषां विरोधं ब्रह्मकर्मसमारभे। ओम भूः ओम भवः ओम महः ओम जनः ओम तपः भोगुं सत्यं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो न प्रचोदयात्। ओम आपो ज्योतिरसो ब्रह्मा भवस्वरं भवपाता दुर्दक्षे द्वारा श्री परमेश्वरः मध्यस्यः श्री परमेश्वरः प्रीत्यर्थं शुभाभ्यां शोभने मुहूर्ते श्री महाविष्णोराज्ञया सा प्रवर्तमानस्यः अद्य ब्रह्मणः द्विवार्धे श्वेतवरः कल्पे वैवस्वतमन्तरे कलिगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे श्री गंगा गौरी शंकर देवालये श्री पार्वती देवी देवालये श्री महागणपति देवालये श्री नागेंद्र स्वामी देवालये श्री हनुमत्समेतः सीतारामस्वामी देवालये आलय प्रांगण समस्त देवता ब्राह्मणः गुरुजनः भगवत्सन्निधौ अस्मिन् वर्तमान व्यावहारिका स्वस्ति श्री चान्द्रमण्डल श्री विश्वावसुनाम संवत्सर दक्षिणायने कार्तिक मासे कृष्णपक्षे शरद ऋतौ विधियन्यायां वासराणां वासरहस्तः भृगुवासरः शुभवासरे रोहिणी नक्षत्रे शुभनक्षत्रे शुभकरणे शुभ एवं विशेषविशिष्टायां शुभतिथौ श्रीमान् श्रीमतः गोत्रोद्भवस्यः रेवणीचन्द्र भक्तजन नाना गोत्रोद्भवस्यः नाना नामधेयस्यः ग्रामक्षेमा स्थैर्यधैर्य विजय अभय ऐरारोग्य ऐश्वर्याधि अभिवृद्ध्यर्थं वृत्ति विद्या व्यापार वाणिज्य पशुसंपद व्यवसाय अभिवृद्धि सिद्ध्यर्थं धनधान्य संपत्त्यर्थं धनकनक वस्तु वाहनादि अभिवृद्धि सिद्ध्यर्थं श्री गंगा गौरी शंकर देवता अनुग्रहार्थ सिद्ध्यर्थं गोत्रोद्भवस्यः नागल्ल गोत्रोद्भवस्यः कर्णी महिधर नामधेयस्यः पद्मज नामधेयस्यः पृथ्वी नामधेयस्यः माधवी नामधेयस्यः सहकुटुम्बस्यः एरिसट्ट गोत्रोद्भवस्यः पेण्डर वेंकटगौडेश्वर नामधेयस्यः बालत्रिपुरा सुन्दरीदेवी नामधेयस्यः सहकुटुम्बस्यः पडगिसर गोत्रोद्भवस्यः करव सुब्बाराव नामधेयस्यः विजयलक्ष्मी नामधेयस्यः चिरंजीव गणेश कुमार नामधेयस्यः गौतम बाबू नामधेयस्यः नागेश्वर नामधेयस्यः नल्ली नामधेयस्यः चिरंजीव अखिला सौजन्य नामधेयस्यः गौतमी नामधेयस्यः गंगाधर दिलीप नामधेयस्यः किशति नामधेयस्यः इंद्रावती नामधेयस्यः आंजनेय नामधेयस्यः शारदा नामधेयस्यः सहकुटुम्बस्यः पुट्नोळ गोत्रोद्भवस्यः मोक्ल वेंकटगिरि नामधेयस्यः मंगम नामधेयस्यः
मल्लारेड्डी नामधेयः अन्नपूर्ण नामधेयः कोटिरेड्डी नामधेयः विजय नामधेयः कृष्णारेड्डी नामधेयः गंगादेवी नामधेयः श्रीनिवास नामधेयः पद्मावत नामधेयः चिरंजीव धीरज नामधेयः चंद्रमल्लारेड्डी नामधेयः सुनीता नामधेयः सोमल पुल्लारेड्डी नामधेयः मल्लेश्वर नामधेयः काकनूरी सुब्बारेड्डी नामधेयः विजयलक्ष्मी नामधेयः सहगणपस्य सनगबलगोत्रोद्भवस्य सर्वेणी वेंकटेश्वर नामधेयः लक्ष्मण नामधेयः मट्टय नामधेयः नागरक्षण नामधेयः चिरंजीव राकेश नामधेयः राजेश्वर नामधेयः सुरेश कुमार नामधेयः सावित्री नामधेयः चिरंजीव स्नेहाश नामधेयः मनोज नामधेयः सहगणपस्य पडेसर गोत्रोद्भवस्य कलवल प्रसुब्बाराव नामधेयः कृष्ण कुमार नामधेयः जानकी रामाराव नामधेयः दुर्गा भवानी नामधेयः मानस लक्ष्मी नामधेयः शरण्य नामधेयः तिरुमलेश नामधेयः वेंकट सुब्रह्मण्य नामधेयः कुसुम कुमार नामधेयः चिरंजीव मोहनीश नामधेयः निखिलेश नामधेयः सगडंबस्य नूरेड गोत्रोद्भवस्य मुडेड नारायण नामधेयः ज्योति नामधेयः चैतन्य नामधेयः विष्णुवर्धन नामधेयः सगडंबस्य विसर्ग गोत्रोद्भवस्य पेंडर वेंकट रामाराव नामधेयः सुब्रह्मण्य नामधेयः श्रीनिवास नामधेयः सावंत नामधेयः चिरंजीव पवित्र श्री लक्ष्मी गायत्री नामधेयः जयवीर नंदन नामधेयः सगडंबस्य कुडुतुनाड गोत्रोद्भवस्य गोपिरेड्डी मल्लारेड्डी नामधेयः नागकृष्ण नामधेयः चिरंजीव वेंकट भार्गवरेड्डी नामधेयः श्रवण नामधेयः सगडंबस्य आत्रेय गोत्रोद्भवस्य वेलगपुडी श्रीनिवास नामधेयः सुधार नामधेयः मनोज कुमार नामधेयः यशवंत नामधेयः सगडंबस्य बरिसट गोत्रोद्भवस्य मंडल वेंकटरत्न नामधेयः नरसिंहपुत्र नामधेयः श्रीश नामधेयः चिरंजीव साईराम नामधेयः साई काव्य नामधेयः सगडंबस्य विपवल गोत्रोद्भवस्य चक्रक पंडारी नामधेयः सावित्री नामधेयः वेंकट सुरेश नामधेयः वेंकट नरसिंह नामधेयः श्री वेंकटरमण फर्टिलाइजर्स ग्रुप ऑफ इंडस्ट्रीज व्यापार नामधेयः सगडंबस्य फस्ट्रेड गोत्रोद्भवस्य इंदूरी तिरुपति नामधेयः नागेंद्र नामधेयः प्रशांत रेड्डी नामधेयः पद्मावत नामधेयः चिरंजीव दीक्षित रेड्डी नामधेयः सगडंबस्य पडेसर गोत्रोद्भवस्य कलवल राघवेश्वर नामधेयः बंगम नामधेयः मणिकंठ नामधेयः भूहा नामधेयः चिरंजीव नित्यश्री नामधेयः गीतिका श्री नामधेयः श्री लक्ष्मी रामांजनेय ब्रोकर्स व्यापार नामधेयः वेंकट हनुमान काटन ट्रेडर्स व्यापार नामधेयः सगडंबस्य निरकाल गोत्रोद्भवस्य देवति सत्यनारायण नामधेयः सुब्बम नामधेयः वीर वेंकट नागब्रह्म नामधेयः गौतमी नामधेयः श्रीचक्र गोत्रोद्भवस्य मोडपत्र ईश्वर नामधेयः वेंकट नामधेयः नागमणि नामधेयः चंद्रपद्मवश नामधेयः लोकेश गुप्त नामधेयः सगडंबस्य सूर्य गोत्रोद्भवस्य कालंगी राज्यलक्ष्मी नामधेयः सुरेश कुमार नामधेयः लक्ष्मी कल्याण नामधेयः नागलक्ष्मी नेह नामधेयः नागचैतन्य नामधेयः सगडंबस्य एनोड गोत्रोद्भवस्य अन्नारेड्डी चिन्नगिरि नामधेयः वेंकट लक्ष्मण नामधेयः राम सुब्बारेड्डी नामधेयः लक्ष्मी सिंधु नामधेयः चिरंजीव गगन नामधेयः सगडंबस्य मल्लेकुल गोत्रोद्भवस्य मंडली कोंड नामधेयः रमण नामधेयः अंगी नामधेयः वेंकटेश बाबू नामधेयः सगडंबस्य पट्टण गोत्रोद्भवस्य कटारु श्री नामधेयः नागेंद्र नामधेयः चिरंजीव वेंकट धनुष नामधेयः सगडंबस्य अक्षत्र गोत्रोद्भवस्य ऊरिवेणि वेंकटेश्वर नामधेयः लिंगम नामधेयः महेश नामधेयः रम्य नामधेयः चिरंजीव रोहित नामधेयः मनमित नामधेयः रमेश नामधेयः काव्य नामधेयः चिरंजीव ऋषिवर्धन नामधेयः मोक्षित साई नामधेयः सहगडंबस्य कोलार गोत्रोद्भवस्य यदुगुरि भूलक्ष्मी नामधेयः चिरंजीव वेंकट मोहन कृष्ण नामधेयः भवानी नामधेयः यदुगुरि नरसिंहराव नामधेयः सगडंबस्य कुमार गोत्रोद्भवस्य जलपल सीताभाई नामधेयः श्रीनायक नामधेयः जयभाई नामधेयः चिरंजीव सोमशेखर नायक नामधेयः कार्तिक नायक नामधेयः सगडंबस्य रेचल गोत्रोद्भवस्य सेट्टिपल्ली वेंकट लोकेश नामधेयः सत्यवत नामधेयः लक्ष्मी शर्वाणी नामधेयः ललिता श्रीहरिणी नामधेयः सहगडंबस्य अरविचंद्र गोत्रोद्भवस्य पट्टपल्ली कृष्णमोहन नामधेयः लक्ष्मी नामधेयः प्रेम सागर नामधेयः चरपत नामधेयः लक्ष्मण नामधेयः सहगडंबस्य विसर्ग गोत्रोद्भवस्य श्री महालक्ष्मी मर्चेंट व्यापार नामधेयः पेंडार वेंकट रामाराव नामधेयः रत्नावली नामधेयः साई वेंकट नामधेयः हरिका नामधेयः सहगडंबस्य इलगोडी गोत्रोद्भवस्य ताडिपत्री चिन्नकुमार नामधेयः कोटेश्वर नामधेयः नागार्जुन नामधेयः नागलक्ष्मी नामधेयः चिरंजीव यश्विन संजना नामधेयः सहगडंबस्य पवार गोत्रोद्भवस्य वाकड़ावत बद्दू नायक नामधेयः चरकाभाई नामधेयः श्री नायक नामधेयः भागी भाई नामधेयः ब्रह्म नायक नामधेयः पद्मश्री भाई नामधेयः चिरंजीव शिवप्रभु भाई नामधेयः अश्विन भाई नामधेयः महेश नायक नामधेयः सहगडंबस्य दुर्गावत गोत्रोद्भवस्य भूक्य चनवाक्य नायक नामधेयः लक्ष्मी भाई नामधेयः चिरंजीव वाक्य नायक नामधेयः आंजनेय नायक नामधेयः सगडंबस्य कुमार गोत्रोद्भवस्य जनपद गोविंद नायक नामधेयः लच्छी भाई नामधेयः सुरेश नायक नामधेयः अंजलि भाई नामधेयः हर्षवर्धन नायक नामधेयः प्रवीण नायक नामधेयः कृष्ण नायक नामधेयः सहगडंबस्य अक्षत्र गोत्रोद्भवस्य ऊरिवेणि सत्य नामधेयः सुब्बम नामधेयः नागेश्वर नामधेयः अंजम नामधेयः
श्रीनिवास नामदेस्यः श्रीलेख नामदेस्यः पूजित नामदेस्यः सकटपस्यः बलिराजस्य गोत्रोद्भवस्यः बलिशेट्टि रघुराम नामदेस्यः वेंकटपद्मज नामदेस्यः वर्षित नामदेस्यः वेंकट साईनाथ नामदेस्यः पूज्य श्री वेंकट साई स्टील्स व्यापार नामदेस्यः परमगौड़ गोत्रोद्भवस्यः पारिडिचन कृष्णारेड्डी नामदेस्यः अन्यम नामदेस्यः अंजरेड्डी नामदेस्यः हनुमतरेड्डी नामदेस्यः वेंकट नामदेस्यः सकटपस्यः श्रीशेट्ट गोत्रोद्भवस्यः मोडपत्र वेंकट सुब्बम्म नामदेस्यः मोडपत्र वेंकट कोडेश्वर नामदेस्यः वेंकट रमादेवी नामदेस्यः चिरंजीव सौम्य गायत्री नामदेस्यः हर्ष सुविधा नामदेस्यः गायत्री आयुष व्यापार नामदेस्यः सकटपस्यः चीमन गोत्रोद्भवस्यः भुग्य हरिनायक नामदेस्यः लक्ष्मीभाई नामदेस्यः चिरंजीव वीरशिवमल्लेश नामदेस्यः जशीभाई नामदेस्यः सकटपस्यः मत्स्य गोत्रोद्भवस्यः डेनागत रामबाबु नायक नामदेस्यः कोडेश्वरीभाई नामदेस्यः चिरंजीव गोवर्धन नायक नामदेस्यः निरंजन नायक नामदेस्यः रामचरण नायक नामदेस्यः सकटपस्यः परमगौड़ गोत्रोद्भवस्यः पारिडी नायक नामदेस्यः मल्लेश नामदेस्यः रामांजरेड्डी नामदेस्यः मौलिक नामदेस्यः नितीश रेड्डी नामदेस्यः प्रज्ञश्री नामदेस्यः शिवारेड्डी नामदेस्यः पारिडी मल्लारेड्डी नामदेस्यः मोक्तल कोटम नामदेस्यः सहगणपस्यः वसिष्ठ गोत्रोद्भवस्यः कुडुमल शिवरामराव नामदेस्यः हनुमाय नामदेस्यः गोपालकृष्णमूर्ति नामदेस्यः सुवर्ण संजय नामदेस्यः गोपालराव नामदेस्यः हनुमत कुमार नामदेस्यः वेंकट सुरेश कुमार नामदेस्यः श्रीश नामदेस्यः चिरंजीव अनिरुद्ध नामदेस्यः वरलक्ष्मी हेमय नामदेस्यः मधुरी नामदेस्यः सहगणपस्यः आर्तेश गोत्रोद्भवस्यः नूतनवाटी महालक्ष्मी नामदेस्यः वेंकट नागगोपाल कृष्ण नामदेस्यः राजीव श्री नामदेस्यः श्रीहर्ष नामदेस्यः आदित्य नामदेस्यः सहगणपस्यः नानाल गोत्रोद्भवस्यः पुरुचर साम्राज्य नामदेस्यः नरसिंहारेड्डी नामदेस्यः चंद्रगण नामदेस्यः रामचंद्रारेड्डी नामदेस्यः प्रणति नामदेस्यः चंद्रशेखरेड्डी नामदेस्यः वसंत नामदेस्यः सहगणपस्यः वैशख गोत्रोद्भवस्यः मंडल वेंकटरत्न नामदेस्यः नरसिंहराव नामदेस्यः लक्ष्मी नामदेस्यः चिरंजीव दिव्य नामदेस्यः रम्य नामदेस्यः लावण्य नामदेस्यः सहगणपस्यः परमगौड़ गोत्रोद्भवस्यः पारिडी मदरेड्डी नामदेस्यः अनुसूय नामदेस्यः सैदारेड्डी नामदेस्यः भव्य नामदेस्यः सहगणपस्यः गोवल गोत्रोद्भवस्यः पोलु सुब्बारेड्डी नामदेस्यः विजयलक्ष्मी नामदेस्यः चिरंजीव वेंकट साई हर्षित नामदेस्यः वेंकट साई प्रणीत नामदेस्यः सहगणपस्यः रामांजी गोत्रोद्भवस्यः वीर श्रीनिवास नामदेस्यः श्रीधर नामदेस्यः वैष्णवी नामदेस्यः नवीन कुमार नामदेस्यः पुन्नम नामदेस्यः सहगणपस्यः पुल्ला गोत्रोद्भवस्यः बावल वेंकटेश्वरी नामदेस्यः गोविंद नामदेस्यः नागिरेड्डी नामदेस्यः रजनी नामदेस्यः चिरंजीव लोकनाथ रेड्डी नामदेस्यः देवांग रेड्डी नामदेस्यः सहगणपस्यः नक्षत्र गोत्रोद्भवस्यः ऊरिमिट्टि वेंकయ్య नामदेस्यः श्रीनिवास नामदेस्यः अनुराध नामदेस्यः चिरंजीव नागेश्वर नामदेस्यः निखिलेश नामदेस्यः सहगणपस्यः नक्षत्र गोत्रोद्भवस्यः ऊरिमिट्टि वेंकटेश्वर नामदेस्यः श्रीश नामदेस्यः चिरंजीव लास्य नामदेस्यः पल्लवी नामदेस्यः गुरुडु नामदेस्यः अन्नपूर्णम नामदेस्यः सहगणपस्यः पसुरेड्डी गोत्रोद्भवस्यः यश्वीर अभय नामदेस्यः अंजम नामदेस्यः अनुष नामदेस्यः मणिकंठ नामदेस्यः सहगणपस्यः पसुरेड्डी गोत्रोद्भवस्यः वत्स वेंकटेश्वर नामदेस्यः भयम नामदेस्यः येडुगंड नामदेस्यः दंडय नामदेस्यः भुवनेश्वर नामदेस्यः नागेंद्र बाबू नामदेस्यः सहगणपस्यः इडपाल गोत्रोद्भवस्यः मुलुवडि अशोक रेड्डी नामदेस्यः लक्ष्मी नामदेस्यः चिरंजीव नागग्रीष्म रेड्डी नामदेस्यः देवी सहस्र रेड्डी नामदेस्यः सकटपस्यः पचनड गोत्रोद्भवस्यः चंद्रबोधराज नामदेस्यः वेंकट नामदेस्यः नागज्योति नामदेस्यः सकटपस्यः मार्केंडेय गोत्रोद्भवस्यः कुल्ली वेंकटेश्वर नामदेस्यः मनलक्ष्मी नामदेस्यः शिवकुमार नामदेस्यः कोमली कीर्ति नामदेस्यः सहगणपस्यः विपद गोत्रोद्भवस्यः येपुरी कृष्णमोहन नामदेस्यः येपुरी सुरेश नामदेस्यः सहगणपस्यः पसुनेड गोत्रोद्भवस्यः तिरुमलगुडी सुब्बोरा नामदेस्यः गरुम नामदेस्यः कंडप नामदेस्यः सहगणपस्यः जन्नेर गोत्रोद्भवस्यः बुच्चबाबु नामदेस्यः पालक नामदेस्यः अर्जुन नामदेस्यः अशोक वर्धन नामदेस्यः सहगणपस्यः नक्षत्र गोत्रोद्भवस्यः ऊरिमिट्टि वेंकटेश्वर नामदेस्यः भूलक्ष्मी नामदेस्यः अखिल नामदेस्यः यशवंत नामदेस्यः अर्जुन नामदेस्यः सहगणपस्यः श्यामलगुडी गोत्रोद्भवस्यः भंडार सुब्बಯ್ಯ नामदेस्यः गोविंद नामदेस्यः साई बाबा नामदेस्यः मल्लिका नामदेस्यः राजू नामदेस्यः प्रियांक नामदेस्यः चिरंजीव शिवानी नामदेस्यः अवनी नामदेस्यः रुद्र नामदेस्यः जयश्री नामदेस्यः सहगणपस्यः उल्लोट गोत्रोद्भवस्यः मुक्कु श्रीनिवास रेड्डी नामदेस्यः पद्म नामदेस्यः वेंकट चंद्रशेखर नामदेस्यः सहगणपस्यः उपनोड गोत्रोद्भवस्यः श्यामल आर्यरेड्डी नामदेस्यः कुमार नामदेस्यः वेंकटेश्वरी नामदेस्यः पार्वती नामदेस्यः चिरंजीव लीलावती नामदेस्यः कमित नामदेस्यः नागिरेड्डी नामदेस्यः नागमल्लेश्वर नामदेस्यः नरसिंह नामदेस्यः सकटपस्यः
अस्मृतगोत्रोद्भवस्यः तिरुवुडिरायनामधेयस्यः कोटेश्वरनामधेयस्यः कोण्डैनामधेयस्यः रेणुकानामधेयस्यः अखिलेशनामधेयस्यः प्रणीतनामधेयस्यः कोण्डैनामधेयस्यः वेंकटनागमल्लेश्वरनामधेयस्यः सहगणपस्यः विजयगोत्रोद्भवस्यः तलगोलक्काडनामधेयस्यः अन्यनामधेयस्यः तलगोलश्रीनामधेयस्यः सुभाषनामधेयस्यः वेंकटेश्वरनामधेयस्यः श्रीलक्ष्मीवैष्णवीदेवीनामधेयस्यः नागश्रीरामकृष्णनामधेयस्यः सहगणपस्यः परमगौडगोत्रोद्भवस्यः बालिनारायणनामधेयस्यः राजेशनामधेयस्यः ब्रह्मारेड्डिनामधेयस्यः कल्पनानामधेयस्यः चिरञ्जीव वेदसंहितनामधेयस्यः धरणीरेड्डिनामधेयस्यः विष्णुवर्धननामधेयस्यः ईश्वरनामधेयस्यः सहगणपस्यः कृतृणगोत्रोद्भवस्यः गोपिरेड्डिनामधेयस्यः अन्यनामधेयस्यः नागिरेड्डिनामधेयस्यः वीरनारायणनामधेयस्यः रेड्डिनामधेयस्यः मुरुडारेड्डिनामधेयस्यः तुलसीनामधेयस्यः सहगणपस्यः मुरुडगोत्रोद्भवस्यः पल्लेरमणनामधेयस्यः किरणकुमारनामधेयस्यः वेंकटरमादेवीनामधेयस्यः योषधारेड्डिनामधेयस्यः वेंकटनिवेदितनामधेयस्यः सागरपस्यः मुरुडगोत्रोद्भवस्यः पल्ले अंजलिनामधेयस्यः सौजन्यनामधेयस्यः वेंकट आदित्यकुमारेड्डिनामधेयस्यः वेंकट अवन्तिकारेड्डिनामधेयस्यः सागरपस्यः परमगौडगोत्रोद्भवस्यः बालिनेड्डि मन्नेरेड्डिनामधेयस्यः अन्यनामधेयस्यः माधवरेड्डिनामधेयस्यः सहगणपस्यः पैडिपल्लिगोत्रोद्भवस्यः गोत्र सत्यबाबुनामधेयस्यः रामलक्ष्मणामधेयस्यः चिरञ्जीवी सत्यानामधेयस्यः भवन्नामधेयस्यः वेंकयमनामधेयस्यः सहगणपस्यः जडेलगोत्रोद्भवस्यः तिरुमलगुडि मण्डमनामधेयस्यः सहगणपस्यः हरितसगोत्रोद्भवस्यः पालेट सुब्बारावनामधेयस्यः कार्तिक नामधेयस्यः माधुरी नामधेयस्यः लक्ष्मी काव्य नामधेयस्यः सहगणपस्यः प्रकलगोत्रोद्भवस्यः पल्ले गोविंदरेड्डिनामधेयस्यः विजयलक्ष्मीनामधेयस्यः नरसिंहरेड्डिनामधेयस्यः समर्थनामधेयस्यः लावण्यनामधेयस्यः कोटिरेड्डिनामधेयस्यः नीलिवनामधेयस्यः नागिरेड्डिनामधेयस्यः प्रवीणनामधेयस्यः रंगनायकरेड्डिनामधेयस्यः नवेश्रीनामधेयस्यः भवेश्रीनामधेयस्यः सहगणपस्यः विपुलगोत्रोद्भवस्यः लक्ष्मणरेड्डिनामधेयस्यः कोटेश्वरनामधेयस्यः नागार्जुननामधेयस्यः सहगणपस्यः मल्लगोत्रोद्भवस्यः कैवारेड्डिनामधेयस्यः सहगणपस्यः नागलगोत्रोद्भवस्यः कल्याणरेड्डिनामधेयस्यः लक्ष्मणनामधेयस्यः राजमोहनरेड्डिनामधेयस्यः सहगणपस्यः आर्यगडगोत्रोद्भवस्यः अन्यब्रह्मश्रेड्डिनामधेयस्यः मौलिकनामधेयस्यः चिरञ्जीव जयश्रीनामधेयस्यः सुधारेड्डिनामधेयस्यः जयलक्ष्मीनामधेयस्यः सहगणपस्यः विजयगोत्रोद्भवस्यः तलगोलक्काडनामधेयस्यः वीरांजनेयनामधेयस्यः भाग्यलक्ष्मीनामधेयस्यः चिरञ्जीव मुरारिनामधेयस्यः आध्यानामधेयस्यः मल्लिकार्जुननामधेयस्यः सहगणपस्यः भौचकगोत्रोद्भवस्यः पोलूरि कुलारनामधेयस्यः नागलक्ष्मीनामधेयस्यः चंद्रशेखरनामधेयस्यः अनुप्रियांकनामधेयस्यः चिरञ्जीव अभ्यर्थ शंभुकनामधेयस्यः वेंकटपवनकुमारनामधेयस्यः सुकन्यनामधेयस्यः मित्रगौडगोत्रोद्भवस्यः वेत्साल वेंकटेश्वरनामधेयस्यः वेंकटरामनामधेयस्यः राजेशनामधेयस्यः सहगणपस्यः रुद्रगौडगोत्रोद्भवस्यः गरडी वेंकटमल्लिकार्जुननामधेयस्यः विजयलक्ष्मीनामधेयस्यः वेंकटगुरुनाथनामधेयस्यः राधिकानामधेयस्यः सहगणपस्यः नाविडगोत्रोद्भवस्यः परशुकोटेश्वरनामधेयस्यः नागकृष्णनामधेयस्यः सरलानामधेयस्यः कौसल्यनामधेयस्यः प्रवीणनामधेयस्यः विष्णुनामधेयस्यः सहगणपस्यः कंदोडिगोत्रोद्भवस्यः कोंगा लक्ष्मीनामधेयस्यः कोंगा वेंकटेश्वरनामधेयस्यः रमणानामधेयस्यः चिरञ्जीव भवानीनामधेयस्यः त्रिलोकेश्वरीनामधेयस्यः वैष्णवीनामधेयस्यः कोंगा रामारावनामधेयस्यः कोंगा आदिलक्ष्मीनामधेयस्यः चिरञ्जीव विनयनामधेयस्यः आराध्यनामधेयस्यः सहगणपस्यः चिरागगोत्रोद्भवस्यः सोमल रवीन्द्ररेड्डिनामधेयस्यः शान्तुर्यनामधेयस्यः वेंकटनागकृष्णनामधेयस्यः महेश्वरीनामधेयस्यः सहगणपस्यः एनिगडगोत्रोद्भवस्यः नगिरी श्रीनामधेयस्यः लक्ष्मणनामधेयस्यः नागभवननामधेयस्यः सहगणपस्यः विगावतगोत्रोद्भवस्यः मुख्यरामनायकनामधेयस्यः जमुनाभाईनामधेयस्यः श्रीरामनायकनामधेयस्यः साईरेखभाईनामधेयस्यः सहगणपस्यः अक्षत्रगोत्रोद्भवस्यः वीरनागेनामधेयस्यः प्रलभनामधेयस्यः सतीशनामधेयस्यः अशोकनामधेयस्यः सहगणपस्यः शिवरेगोत्रोद्भवस्यः चित्ता श्रीनिवासरेड्डिनामधेयस्यः नागरेड्डिनामधेयस्यः राजशेखरेड्डिनामधेयस्यः करुणारेड्डिनामधेयस्यः सहगणपस्यः आर्यगडगोत्रोद्भवस्यः अन्नपेदरेड्डिनामधेयस्यः शिवलक्ष्मीनामधेयस्यः अमरलिंगारेड्डिनामधेयस्यः सुनीतानामधेयस्यः चिरञ्जीव अश्विकनामधेयस्यः दीक्षितनामधेयस्यः सहगणपस्यः अन्य ईश्वरनामधेयस्यः सहगणपस्यः पमिडिकुलगोत्रोद्भवस्यः गंगिशेट्टि नासरत्ननामधेयस्यः नागलक्ष्मीनामधेयस्यः रामलिंगेश्वरनामधेयस्यः श्रीलक्ष्मीनामधेयस्यः चिरञ्जीव ऋत्विकनामधेयस्यः हरिहरनामधेयस्यः सहगणपस्यः श्रीरामगोत्रोद्भवस्यः सोमलमल्लारेड्डिनामधेयस्यः पेरमनामधेयस्यः गोपिरेड्डिनामधेयस्यः सहगणपस्यः नगरगोत्रोद्भवस्यः वेन्नपूस वेंकटरेड्डिनामधेयस्यः सुजातनामधेयस्यः समर्थनामधेयस्यः चन्नकेश्वरेड्डिनामधेयस्यः सहगणपस्यः कट्टिडगोत्रोद्भवस्यः कटारि चन्द्रशेखरेश्वरनामधेयस्यः सैतमनामधेयस्यः नागराजनामधेयस्यः नागमल्लिकार्जुननामधेयस्यः सहगणपस्यः मुलगोत्रोद्भवस्यः पल्ले पुन्नारेड्डिनामधेयस्यः कंडारेड्डिनामधेयस्यः अंकम्मनामधेयस्यः सहगणपस्यः पुलिगोडगोत्रोद्भवस्यः अखिलनामधेयस्यः चिरञ्जीव दुर्गा मैत्रेड्डिनामधेयस्यः त्रिविक्रमरेड्डिनामधेयस्यः सहगणपस्यः येरुवागरगोत्रोद्भवस्यः यक्कट्टि सुब्बारेड्डिनामधेयस्यः रामलम्मनामधेयस्यः
सत्यनारायण नामदेशः श्रावणी नामदेशः चिरंजीव हर्षवर्धन नामदेशः कैवल्य अमृतवर्ष नामदेशः सगणपस्यः श्रीरावलगोत्रोद्भवस्यः सोमरशेषम नामदेशः सोमरप्रधान नामदेशः पूर्ण नामदेशः वसंत नामदेशः सहगणपस्यः सानिगोत्रोद्भवस्यः साविडी वेंकटरामय नामदेशः गंगा नामदेशः वेंकटलक्ष्मी नामदेशः नरसिंह नामदेशः वेंकटेश्वर नामदेशः विजयराणी नामदेशः हर्षवर्धन नामदेशः सगणपस्यः हस्तेडी गोत्रोद्भवस्यः वत्स वेंकटेश्वर नामदेशः सीतम नामदेशः सहगणपस्यः अक्षत्र गोत्रोद्भवस्यः उर्विडी गोविंदय नामदेशः वेंकटशेषम नामदेशः वेंकटप्रसाद नामदेशः भाग्यलक्ष्मी नामदेशः मणिकुमार नामदेशः सगणपस्यः पापट गोत्रोद्भवस्यः गोविंद गोविंद नामदेशः अनिता नामदेशः चिरंजीव वेंकट सुरेंद्र नामदेशः सगणपस्यः तांडुल गोत्रोद्भवस्यः कक्कल नारायण नामदेशः अबादेवी नामदेशः पापिरेड्डी नामदेशः महेंद्र नामदेशः सगणपस्यः गोदगड गोत्रोद्भवस्यः सिद्धि नारायण नामदेशः सर्व नामदेशः विजय भास्कर नामदेशः स्वाति नामदेशः चिरंजीव अयाचरी नामदेशः सगणपस्यः कर्मगड गोत्रोद्भवस्यः वारिणी नायक नामदेशः कोडेश्वर नामदेशः वीरारेड्डी नामदेशः अनिता नामदेशः त्रिविक्रमरेड्डी नामदेशः हर्षवर्धन नामदेशः सगणपस्यः कोनार गोत्रोद्भवस्यः वाल्मीकि वेलुगొండ नामदेशः अन्य नामदेशः आंजनेय नामदेशः भारती नामदेशः चिरंजीव अमूल्य नामदेशः अनु नामदेशः श्री नागमणिकंठ नामदेशः सहगणपस्यः प्रसन्नेडी गोत्रोद्भवस्यः येस्विन हरवाय नामदेशः नागराज नामदेशः साई लक्ष्मी नामदेशः चिरंजीव श्री हरिका नामदेशः तेजस्वी नामदेशः सवै नामदेशः सुंदरवाणी नामदेशः चिरंजीव भार्गव कीर्ति नामदेशः गौतम अक्षय नामदेशः सहगणपस्यः पुट्टाळ गोत्रोद्भवस्यः मोत्र नायश्री नामदेशः मंगम नामदेशः जड्डेल गोत्रोद्भवस्यः अंजम नामदेशः इंदूरी अंजम नामदेशः इंदूरी वेंकटेश्वर नामदेशः रामांजम नामदेशः अशोक नामदेशः सहगणपस्यः वेलुवाग गोत्रोद्भवस्यः एकंटी रामसुब्बारेड्डी नामदेशः विजय नामदेशः प्रवीण कुमार नामदेशः पावनी नामदेशः चिरंजीव अविनाश नामदेशः फणिदास नामदेशः सगणपस्यः कोलार गोत्रोद्भवस्यः बालरेड्डी बापाराव नामदेशः अनुषा नामदेशः शैलजा नामदेशः गायत्री नामदेशः शिवमणिकंठ नामदेशः रमण नामदेशः सगणपस्यः जल्लेर गोत्रोद्भवस्यः इंदुर ब्रह्मय नामदेशः श्रीलक्ष्मी नामदेशः श्रीश नामदेशः श्रील नामदेशः करुण्य नामदेशः सिद्धय नामदेशः श्रीलक्ष्मी नामदेशः कोडय नामदेशः सगणपस्यः जनकवारी गोत्रोद्भवस्यः चलवारी जानय नामदेशः सैदम नामदेशः सैदराव नामदेशः मीनावर नामदेशः चिरंजीव स्वामी नामदेशः विजय कौशिक नामदेशः सगणपस्यः पस्मेड गोत्रोद्भवस्यः त्रिपुरगुडी श्रीनु नामदेशः उच्चम नामदेशः मनकरे नामदेशः अरुण नामदेशः शिवमणि नामदेशः कृष्ण नामदेशः प्रेम चैतन्य नामदेशः शेखर नामदेशः पवित्र नामदेशः हर्ष नामदेशः साई नामदेशः संध्या नामदेशः पिच्चम नामदेशः सगणपस्यः पाडवळ गोत्रोद्भवस्यः कंडवेन श्री नामदेशः भूलक्ष्मी नामदेशः वीर नागशिव नामदेशः अनिता नामदेशः सहगणपस्यः अक्षत्र गोत्रोद्भवस्यः उर्विडी गंगुल नामदेशः लक्ष्मी नरसिंह नामदेशः बालराय नामदेशः विक्राय नामदेशः मणिकंठ नामदेशः ऐश्वर्य नामदेशः सगणपस्यः अमगळ गोत्रोद्भवस्यः बालिडी मनेरेड्डी नामदेशः कोडेश्वर नामदेशः गुरुब्रह्मरेड्डी नामदेशः सगणपस्यः लीलावत गोत्रोद्भवस्यः जलम गोविंद नायक नामदेशः रामलू भाई नामदेशः बालाजी नायक नामदेशः भाग्य नायक नामदेशः केशरी भाई नामदेशः सहगणपस्यः ताटपड़ गोत्रोद्भवस्यः परसला श्री रमेश बाबू नामदेशः सुवर्ण लक्ष्मी नामदेशः सगणपस्यः शिवल गोत्रोद्भवस्यः वज्राल सुंदर रामरेड्डी नामदेशः वरलक्ष्मी नामदेशः सुधाकर्णी नामदेशः श्रीलक्ष्मी नामदेशः चिरंजीव विवेक रेड्डी नामदेशः सगणपस्यः शिवल गोत्रोद्भवस्यः वज्राल श्रीनिवास रेड्डी नामदेशः आनंद नामदेशः विनर नामदेशः जगत सूर्य रेड्डी नामदेशः रवींद्र रेड्डी नामदेशः चंद्र नामदेशः चिरंजीव यमुना रेड्डी नामदेशः सगणपस्यः मुद्राळ गोत्रोद्भवस्यः पुट्टूरी चनकेश्वर नामदेशः साई अमूल्य नामदेशः कृष्णा रेड्डी नामदेशः दर्शना रेड्डी नामदेशः आदिलक्ष्मी नामदेशः सगणपस्यः श्रीरावल गोत्रोद्भवस्यः सोमल पुल्लाडी नामदेशः त्रिवेणी नामदेशः ज्योति नामदेशः रेड्डी नामदेशः सगणपस्यः मृगौड़ गोत्रोद्भवस्यः पल्ले हनुमंतरेड्डी नामदेशः विक्रम नामदेशः परमगौड़ गोत्रोद्भवस्यः बालिडी नायक नामदेशः धनलक्ष्मी नामदेशः चिरंजीव भारती नामदेशः प्रभाकर नामदेशः भास्कर नामदेशः सगणपस्यः चनकेश्वर नारायण नामदेशः जयम नामदेशः सगणपस्यः पापट गोत्रोद्भवस्यः गोंगडी अनंतरामरेड्डी नामदेशः श्रीनिवास रेड्डी नामदेशः रमण नामदेशः चिरंजीव रंगसुब्बारेड्डी नामदेशः सगणपस्यः एन्नोड गोत्रोद्भवस्यः अन्नारेड्डी पेदगिरि नामदेशः वेंकटगौड नामदेशः सुब्बारेड्डी नामदेशः श्रावणी नामदेशः चिरंजीव लक्ष्मी दिव्य नामदेशः पुनीत विनायक रेड्डी नामदेशः सगणपस्यः मलसंड गोत्रोद्भवस्यः
अन्ना वेंकटकोटेश्वर नामधेयस्य मल्लिकार्जुन नामधेयस्य लावण्य नामधेयस्य चिरंजीव विष्णु नामधेयस्य श्री निखिल श्री विष्णु नामधेयस्य सकलमस्य निरगुणगोत्रोद्भवस्य पटुमूर्ति नागेश्वर नामधेयस्य भूलक्ष्मी नामधेयस्य रामाराव नामधेयस्य श्वेत नामधेयस्य चिरंजीव हारिका नामधेयस्य चंदना नामधेयस्य प्रभुत्वार नामधेयस्य सहगणपस्य कुंदेटगोत्रोद्भवस्य योगानंद चौधरी नामधेयस्य स्टार एक्स ग्लोबल व्यापार नामधेयस्य सुपरक्षम नामधेयस्य नरसिंह नामधेयस्य प्रदीप नामधेयस्य सहगणपस्य उदरोडगोत्रोद्भवस्य उच्चकोटि नामधेयस्य वीरम नामधेयस्य वेंकटरामरेड्डी नामधेयस्य अनुराध नामधेयस्य चिरंजीव सहस्र नामधेयस्य भव्यज्ञ नामधेयस्य सहगणपस्य क्षेमः स्थैर्यः धैर्यः विजयः भयः आयुरारोग्य ऐश्वर्यादि अभिवृद्ध्यर्थं वृत्तिविद्या व्यापार पाणिपंट पशुसंपद व्यवसाय अभिवृद्धि सिद्ध्यर्थं धनधान्य समृद्ध्यर्थं धनकनक वस्तुवाहनादि अभिवृद्धि सिद्ध्यर्थं संपूर्णादि आरोग्य अनुग्रहार्थ सिद्ध्यर्थं श्री गंगा गौरी शंकर देवता अनुग्रहार्थ प्राप्त्यर्थं श्री गंगा गौरी शंकर देवता अनुग्रहार्थ अथ शुद्धोदक जलाभिषेक पंचामृत अभिषेक समर्पयित्वा सह वै देवस्य दूतः ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवा।